Start from Akledyo. अक्लेद्योऽयमदाह्योऽयम् No, it's not Akledyoyam. अक्लेद्यो शोष एव च It is Achedyoyam Adashoyam. Okay. Continue. शोष एव च नित्यः सर्वगतस्थाणुः अचलोऽयं सनातनः Not अव्यक्त्योऽयमचिन्त्यो Avyaktyo. Avyakto. अव्यक्तोऽयमचिन्त्योऽयम् अविकार्योऽयमुच्यते तस्मादेवं विदित्वैनं नानुशोचितुमर्हसि Anusho. नानुशोचितुमर्हसि You should not say Nanuso. Nanusho. Say again that line. Tasmadeva. तस्मादेवं विदित्वैनं नानुशोचितुमर्हसि Bhautau. उभौ तौ न विजान Mahaprana. उभौ तौ न विजानीतः नायं हन्ति न हन्यते न जायते म्रियते वा कदाचित् नायं भूत्वा भविता वा न भूयः अजो नित्यः Hantikam. हन्तिकम् Hmm. हन्तिकम् Hmm. न घातयति न गा- न जा- घातयति हन्तिकम् न घ महाप्राण न घातयति हन्तिकम् वासांसि जीर्णानि यथा विहाय नवानि गृह्णाति नरोपराणि तथा नरोपराणि नरोपराणि तथा शरीराणि विहाय तथा शरीराणि णि तथा शरीराणि शरीर तथा शरीराणि शरीराणि ण तथा शरीराणि शरीराणि विहाय जीर्णानि विहाय जीर्णानि अन्यानि संयाति नवानि देहि नैनं चिन्वन्ति शस्त्राणि नैनं छिन्दन्ति च महाप्राण नैनं छिन्दन्ति शस्त्राणि नैनं दहति पावकः न चैनं क्लेदयन्त्यापः न शोषयति मारुतः अच्छेद्योऽयमदाह्योऽयम् अक्लेद्यो शोष एव च नित्यः सर्वगतस्थाणुः अजो नित्य अजो नित्यः शाश्वतोऽयं पुराणः न हन्यते हन्यमाने शरीरे न जायते म्रियते वा कदाचित् नायं why again शाश्वतोऽयं पुरनो हन्यते हन्यमाने शरीरे then प्रवेदा विनाशिनं नित्यं य एनम् अजमव्ययम् कथं स पुरुषः पार्थ कं गतासु घातयति गतासु न गतासूंश्च नानुशोचितुमर्हसि नानुशोचन्ति पण्डिताः न त्वेवाहं जातु नासं न त्वं नेमे जनाधिपाः जनाधि महापराण जनाधिपाः न चैव न भविष्यामः सर्वे सुख दुःखदाः दुःखदाः Is it, ma'am, can you repeat? सुख दुःखदाः Uh, आगमा Agamapayi so you start from शीतोष्ण शीतोष्णसुखदुःखदाः आगमापायिनो नित्याः तां स्थितिक्षस्व भारत. Ma'am, I do have a doubt. Is it in 14th or 15th? it's 14 Because in 15th it says Samadukha. Oh, yeah over here it is sukha dukha शीतोष्ण सुख दुःख
Hmm. आगमापायिनो नित्याः तांस्ति तिक्षस्व भारत यौ हि न व्यतयन्त्येते नव्यथ यं हि नव्यथ यौ हि न व्यथ व्यतयन्त्येते थ महाप्राण यौ हि न व्यथयन्त्येते पुरुषं व्यथयन्त्येते त इज अल्प प्राण यौ हि न व्यतयन् व्यथ यौ हि न व्यथयन्त्येते पुरुषं पुरुषर्षभा समदुःखसुखं धीरम् समदुःख थ समदुःखसुखं धीरम् सुखम थ समदुःखसुखं धीरम् सोऽमृतत्वाय कल्पते नासतो विद्यते भावः नाभावो विद्यते सतः उभयो छामि पृच्छामि त्वां धर्मसम्मूढचेताः यच्छ्रेयस्यात् निश्चितं ब्रूहि तन्मे शिष्यस्तेऽहं शाधि मां त्वां प्रपन्नं न येन हि सर्वं येन सर्वमिदं ततं विनाशमव्ययस्यास्य न कश्चित् कर्तुमर्हति अ- अम् अन्तवन्तैमे देहाः नित्यस्योक्ताः शरीरिणः अनाशिनो प्रमेयस्य वाच तमुवाच ऋषिकेशः प्रहसन्निव भारत सेनयोरुभयोर्मध्ये विषीदन् सेनयोरुभयोर्मध्ये महाप्राण सेनयोरुभयोर्मध्ये विषीदन्तमिदो वचः श्री षकार न विशेषमूर्धनि षकार विषीदन्तमिदो वचः श्रीभगवानुवाच देहान्तर तथा देहान्तरप्राप्तिः धीरस्तत्र न मुह्यति मात्रा स्पर्शास्तु कौन्तेय शीतोष्णसुख विद्यते सतः विद्यते सतः उभयोरपि दृष्टो महाप्राण उभयोरपि दृष्टोऽन्तः त्वनयोस्तत्त्वदर्शिभिः तत्वदर्शी नॉट धर्षि त्वनयोस्तत्त्वदर्शिभिः अविनाशि तु तद्विद्धि You have prepared well. I was asking you little tougher ones, but now when this video would get uploaded, you watch it yourself. So, and then you sit with the book and watch it, and then you will see where that verse or where that word is coming. And then I'll see you again tomorrow. Okay. We are preparing for the tough. They don't ask such tough things. They'll ask probably a starting of the first pada and the most the third pada. Second and fourth pada, they would not ask. Okay. Carry on, darling. You're well prepared. Hmm? Carry on.